विश्वेरादिति सर्वदा महोदय संस्कृत संरक्षणाय संस्कृत संवर्धनाय संस्कृत साधनं सर्वोत्तमं साधनमस्ति। अहम् अन्ते वक्तुम् इच्छामि यत् यावत् गंगा च गोदा च यावत् विन्ध्य हिमालयौ तावत् संस्कृतभाषायाः कीर्तिर्भवतु भूतले तावत् संस्कृतभाषायाः कीर्तिर्भवतु भूतले इति ओम तद्विष्णुः परमं पदं सदा पश्यन्ति सूरयः देवीव चक्षुराततम् ॐ खं ब्रह्मा ऐनिकमागमः विद्यापारंगतः सकलशास्त्रनिष्णातः धीरघोरयः धृतरः नीरक्षीरविवेकिनः निर्णायकमण्डलः मम सम्मुखे उपस्थिताः प्रतिभागिनश्च अहमद्य भवतां पुरस्तात् विद्यालयेषु संस्कृतमाध्यमेन संस्कृतशिक्षणम् आवश्यकं नास्ति इति विषयम् अधिकृत्य किञ्चित् वक्तुं कामये। आशासे भवन्तः सर्वे ध्यानपूर्वकं श्रोष्यन्ति। मान्यः भाषा निसन्देहं मनुष्य जीवनस्य आधारः, किन्तु यदा भाषा शिक्षणं केवलं परम्परा संवेष्टव्य अथवा सांस्कृतिक गौरवस्य प्रतीकमात्रं मन्यामहे तदा तस्य आवश्यकता वर्तमान जीवनस्य दृष्टः न्यूना भवति। मान्यः संस्कृत भाषा निसन्देहं प्राचीनतमा शास्त्र सम्पन्ना च बभूव, तथापि प्रश्ने उत्पद्यते किमादौ विद्यालयेषु संस्कृत माध्यमेन संस्कृत शिक्षणम् अनिवार्यं भवेत् वा? अत्यंत स्पष्टतया आधुनिक युगस्य केवलं भाषिकं ज्ञानं न, अपि तु विज्ञानं, गणितं, डिजिटल कौशलं, व्यवसायिक दक्षता, तकनीकम् एवं सामाजिक सांस्कृतिक ज्ञानमपि सर्वे जानीमः। किन्तु प्रश्नः एषः, किं विद्यालयेषु संस्कृत माध्यमेन शिक्षणम् आवश्यकं वा? मम उत्तरं न अनिवार्यं, यतोहि एषा नीति व्यवहारतः न यथार्था न। ओम नमो नमः परमादरणीयाः परमसम्माननीयाः निर्णायक महाभागाः तथा च अत्र उपस्थितेभ्यो सर्वेभ्यो मम ज्येष्ठेभ्यो श्रेष्ठेभ्यो कनिष्ठेभ्यो भ्रातृभ्यः भगिनीभ्यश्च सादरं नमो नमः। अद्य अहम् आदित्यः आचार्यकुलस्य छात्रः उत्तराखण्ड संस्कृत अकादमी द्वारा आयोजितायाम् अस्यां राज्यस्तरीय वाद विवाद प्रतियोगितायां वक्तुकामोऽस्मि। अयि मान्याः विद्यालयेषु संस्कृत माध्यमेन संस्कृत शिक्षणम् आवश्यकम् अहम् इत्यस्य विषयस्य पूर्णरूपेण समर्थनं करोमि। अतः वक्ष्ये वदामि यतोहि यत्र उपस्थिताः सर्वेपि तु जानन्ति एव यत् संस्कृत भाषा भाषाणां जननी अस्ति। अस्माकं वेदाः पुराणानि उपनिषदः तथा च अनेके ग्रन्थाः सर्वे तु संस्कृत भाषायामेव सन्ति। तर्हि किमर्थं न अस्माकं विद्यालयेषु शिक्षणं संस्कृत भाषायां भवेत्? अयि मान्याः जनानां मनसि तु भ्रमः वर्तते यत् संस्कृत भाषा आधुनिकी भाषा नास्ति, अपि तु केवलं कर्मकाण्डस्य कृते अस्ति। तथा च अत्र वृद्धेः साधनमपि नास्ति। परन्तु अयि मान्याः अहं सधर्मं वक्तुं शक्नोमि यत् प्राचीनकाले नालन्दा तथा च तक्षशिला विश्वविद्यालयानाम् आधारः संस्कृत भाषा एव आसीत्। येषु विश्वविद्यालयेषु संपूर्ण विश्वस्य छात्राः पठनाय एव आगच्छन्ति स्म। अस्माकं भारते ऋषिमुनयः संस्कृत माध्यमेन पठित्वा एव शास्त्राणां साहित्यानां च निर्माणं कृतवन्तः। ब्रह्मगुप्तः आर्यभट्टः च द्वौ महागणितज्ञौ आस्ताम्, यौ शून्यस्य आविष्कारं कृतवन्तौ। यस्मात् कारणात् एव मान्याः तकनीकी सम्भवं जातम्। यस्मात् कारणात् एव चन्द्रे अन्तरिक्षे गमनं सम्भवम्। महर्षि सुश्रुत द्वारा निर्मिता शतचिकित्सायाः विषये तु कथनमेव न। यस्मात् कारणात् अद्य अनन्त जनाः स्वस्थाः जाताः। अतः एव तु अस्माकं भारतं विश्वगुरुः आसीत्, अस्ति, भविष्यति च। अहं प्रष्टुमिच्छामि मान्याः, किं संस्कृतेन विनैव इति भवितुं शक्यते? न मान्याः, कदापि न। इदं तु सर्वेपि जानन्ति एव यत् अस्माकं भारतस्य प्रतिष्ठे संस्कृतं संस्कृतिस्तथा। तर्हि किमर्थं न संस्कृतस्य प्रचारप्रसारः अस्माकं कर्तव्यः? मान्याः जनानां मनसि तु भ्रमः वर्तते यत् मान्याः अनेकेषु देशेषु तु संस्कृतम् अतीव प्रसिद्धा भाषा, यत्र जनाः संस्कृत पठनाय अत्युत्सुकाः। किं तत्र आधुनिकता नास्ति? अस्ति महोदयाः, अस्ति, अपि तु आधुनिकतायाः आधारः तु संस्कृतमेव अस्ति। परं न जानाम्यहं यत् जनाः किमर्थं कथयन्ति यत् संस्कृतेन आधुनिकता न भविष्यति। इत्येव न साधु सर्वं
भवन्तः एव चिन्तयन्तु मान्याः विज्ञान इतिहास गणित रसायन भौतिकी इत्यादीनां पठन पाठनं संस्कृत माध्यमेन कथं कर्तुं शक्यते संस्कृते पुस्तकानि न सन्ति अपि च ये तत्र विषय विशिष्टाः तकनीकी शब्दाः आधुनिक शब्दाः तेषां संस्कृत भाषायां कथं प्रयोगः करिष्यामः जगति यानि नूतनानि अनुसन्धानानि सञ्जायन्ते तेषां विषये कथं जानीमः वयं यदि विद्यालयेषु संस्कृत माध्यमेन पठामः अपि तदापि महाविद्यालयेषु विश्वविद्यालयेषु वा यदा गमिष्यामः तदा कथं पठिष्यामः विश्वस्य अनेकेषु देशेषु गत्वा कथं कार्यादिकं करिष्यामः अयि विश्वस्य वार्तां तु त्यजन्तु मान्याः भारतमेव बहु विशालो देशः विविधाश्चत्र भाषाः तासां भाषाणां भाषकाः संस्कृतेन अत्यधिकतराः ते कथं संस्कृतम् अवगमिष्यन्ति सर्वान् यदि बलात् संस्कृत पठनाय वदामः चेत् तेषाम् अधिकाराणामपि हननमेव सञ्जायते संस्कृतस्य कति भाषकाः सन्ति अद्य तान् संस्कृत भाषकान् वयम् अङ्गुलिपरिमाणे गणयितुं शक्नुमः शारीरिक विकासः मानसिक विकासः बौद्धिक विकासः आध्यात्मिक विकासः इति एतेषां वर्णनं संस्कृते एवं प्रकारेण विद्यते अन्नमय कोशः मनोमय कोशः प्राणमय कोशः विज्ञानमय कोशः आम्नमय कोशश्च अतः संस्कृत माध्यमेन विषयाणां शिक्षणस्य फलं शिक्षार्थिनां सर्वाङ्गीण विकासः अतः संस्कृत माध्यमेन संस्कृत शिक्षणम् आवश्यकम् अस्ति संस्कृत्या साक्षात् रूपेण प्रति अवतरामि मम विषयो वर्तते विद्यालयेषु संस्कृत माध्यमेन संस्कृत शिक्षणम् आवश्यकम् अस्य विषयस्य विपक्षे किञ्चित् वक्तुकामोऽस्मि आशासे अत्र उपस्थिताः सर्वेपि ध्यानेन श्रोष्यन्ति मम उत्साहवर्धनं च करिष्यन्ति अयमान्याः वादपक्षे मम मित्रेण बहवः सिद्धान्ताः समुपस्थापिताः अधुना एकं सिद्धान्तम् अहमपि स्मरामि यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते अर्थात् प्रयोजनं विना तु मन्दः सर्वेभ्यो नमो नमः मम नाम अनुज पोखरियाल अस्ति अहं श्री केदारनाथ संस्कृत महाविद्यालये शोणितपुर लक्ष्मणी सुदृढव्याकस्य पूर्वमध्यमाया छात्रा अस्मि सम्प्रति उत्तराखण्ड संस्कृत अकादमी हरिद्वार द्वारा आयोजितायां राज्यस्तरीय संस्कृत वाद प्रतियोगितायां विद्यालयेषु संस्कृत भाषा संस्कृत शिक्षणम् आवश्यकम् अस्ति इत्यस्मिन् विषये पक्षे स्वविचारान् प्रस्तौमि संस्कृतस्य शिक्षा संस्कृत माध्यमेन यदा क्रियते तदा भाषा प्रभावः स्वाभाविकः भवति यदा अंग्रेजी शिक्षा अंग्रेजी भाषा माध्यमेन भवति तद्वत् संस्कृतस्य शिक्षा अपि तदेव युक्तं बालकः संस्कृत वाक्यानि श्रुत्वा पठित्वा मातृभग्नस्य मम नाम दीपक लोधी अहं संस्कार भारती संस्कृत उत्तर मध्यमा विद्यालय छात्रः अस्मि अद्य अहं वाद-विवाद प्रतियोगितायां भवतां सम्मुखे छात्रस्य बौद्धिक विकासाय कृत्रिम बुद्धिमत्ता AI आवश्यकी इति वादपक्षे स्वमतं प्रस्तौमि कृपया ध्यानेन शृण्वन्तु मम उत्साहं च वर्धयन्तु कृत्रिम बुद्धि AI किं भवति प्रथमिति ज्ञातुं महोदय कृत्रिम बुद्धि AI संगणक विज्ञानस्य एक शाखा अस्ति या यन्त्राणां कृते मानव तर्कं समस्या निराकरण क्षमता च प्रददाति येन ते कदा यदि विद्यार्थी कृत्रिम बुद्धिं न जानाति महोदय छात्राणां बौद्धिक विकासाय कृत्रिम बुद्धे AI आवश्यकता अस्ति इति उक्त्वा अहं विरमामि धन्यवादः सर्वेभ्यो नमो नमः पाणिनि मंडप शोभायमानः सम्माननीय अध्यक्ष महोदय आदरणीय निर्णायक मंडलाः तथा उपस्थित गुरुजनाः अद्य अस्मिन् वाद विवादे मम विषयः अस्ति छात्राणां बौद्धिक विकासाय कृत्रिम बुद्धे AI आवश्यकता नास्ति महोदय अद्य अस्मिन् वैज्ञानिक युगे कृत्रिम बुद्धे AI अत्यधिक प्रचारः अस्ति इति मिथ्यापवादं श्रुत्वा एव मन्ये मम विपक्षी मित्रेण अपि छात्राणां बौद्धिक विकास जगन्नाथ स्वामी नयन पथगामी भवतु अत्र समुपस्थिताः अस्याः वाद-विवाद प्रतियोगितायाः निरक्षीर विवेकिनो निर्णेतृवर्याः समुपस्थिताः श्री गुरुचरणाः अन्ये च आदरणीयाः श्रोतारः सर्वेषां कृते मे प्रणतयः
खंड संस्कृत अकादम्या आयोजितायां संस्कृत वादविवाद प्रतियोगितायां प्रतीयमाने छात्रस्य बौद्धिक विकासाय कृत्रिम बुद्धिमत्ता आवश्यकी इत्यस्मिन् विषये पक्षे विवक्षुरस्ति। मान्य केवलं छात्रः पशुरिव जीवनं जीवितुमर्हति। मूढबधिराणामेव च जीवनं जीवितुमर्हति। पुरातन परम्पराचरणेन धर्म संप्रदाय विशेष दृष्टिमतिरिच्य छात्रस्य नैव तत्र सामाजिकी दृष्टि, नैव तत्र आर्थिकी दृष्टि, नैव तत्र वैश्विकी दृष्टि, नैव तत्र राष्ट्रीय दृष्टि, नैव तत्र अंतरराष्ट्रीय दृष्टि, नैव तत्र आधुनिक तकनीकी दृष्टि। वर्तमाने आधुनिक तकनीक बहुविध यंत्र प्रयोगैः कृत्रिम बुद्धिमत्तोपयोगेन च छात्रस्य व्यापको बौद्धिक विकासः छात्र मानव जीवलोक कल्याणार्थं भौतिक ज्ञान विज्ञान परिचयार्थं च प्रामुख्यमा भजते नास्ति संदेहः भौतिक मान्याः इदानीन्तनः छात्रस्तु प्रतिपक्षं कृत्रिम बुद्धिमत्ता स्वरूपमेवाचरन् बुद्धि विवेक कर्मणानुसारं वेधमानमस्ति सुगम सरल रीत्या च भौतिक जीवन पथे अग्रेसरति एतावान् प्रभाव आपतितो यद् अकादमी निर्धारित वादविवाद शीर्षकमपि प्रतिभागी छात्रः कृत्रिम बुद्धिमत्ता यन्त्रेण परिशोधयति अन्वेषयति। कृत्रिम बुद्धिमत्ता आर्टिफिशियल इंटेलिजेंस एतादृशी तकनीकी वर्तते या मानव बुद्धिमत्तेव नाना मानव निर्मित कृत्रिम यन्त्राणि सामाजिक व्यक्तिगताधीनाना भेदैरपि व्यभिर्यते कृत्या मानवेन वा निर्मितं यद् वस्तु तत् कृत्रिमम् अभिकथ्यते। बुद्धेर्योग्यता शक्तिः सामर्थ्यं चेति बुद्धिमत्ता पदेनापि व्यज्यते। महोदयाः उपर्युक्त बुद्धिमत्तुळ वैशिष्ट्य लक्षणानुसारं पक्षे मदीय सहपाठिना विहित प्रस्तुत तर्क शब्द प्रमाणानुसारं च सर्वादौ छात्रस्य बौद्धिक विकासाय कृत्रिम बुद्धिमत्ता यै आवश्यकीति निर्धारिते शीर्षके एव विरोधः भासः प्रतीयते। बौद्धिकस्य विकासाय छात्रस्य आवश्यकी कथं कृत्रिम बुद्धिमत्ता विरोधाभासो विजायते। इदानीं राजकीय कॉलेज बसु केदार रुद्रप्रयागतः आगयामि। पक्षे अस्ति आयशा विपक्षे पूजा। नमो नमः। मम नाम आयशा अस्ति। अहं द्वादश कक्षायां पठामि। मम विद्यालय नाम राजकीय वरिष्ठ माध्यमिक विद्यालय बसुकेदार अस्ति। अहम् अस्मिन् संस्कृत प्रतियोगितायां वाद विवादे प्रतिभागं करोमि। वाद विवादे विषयः अस्ति छात्रस्य बौद्धिक विकासाय कृत्रिम बुद्धिमत्ता AI आवश्यकी। एतस्मिन् विषये अहं पक्षं स्वविचारान् प्रस्तौमि। कृत्रिम बुद्धेः उत्पत्ति 50-उत्तरे-90तमे वर्षे अभवत्। कृत्रिम बुद्धि कृत्रिम रूपेण विकसितानि बौद्धिक क्षमतानि निर्दिशति। एतेन माध्यमेन संगणकतन्त्रं रोबोटिक प्रणाली वा निर्मीयते यस्य तर्कस्य आधारेण मानव मस्तिष्कं कार्यं करोति तस्य आधारेण चालितुं प्रयत्नं क्रियते। कृत्रिम बुद्धेः पिता जॉन मैकार्थी इत्यस्य मते बुद्धिमान यन्त्राणां विशेषतः बुद्धिमान संगणक प्रोग्रामाणां निर्माणस्य विज्ञान अभियांत्रिकी च अर्थात् यन्त्रे प्रदर्शिता बुद्धि एव कृत्रिम बुद्धिमत्ता संगणक नियंत्रित रोबोट अथवा सॉफ्टवेयर निर्मितुं पद्धति यत् मनुष्याणामेव बुद्धिपूर्वकं चिन्तयितुं शक्नोमि। मानव मस्तिष्कं समस्यानां समाधानं कुर्वन् कथं चिन्तयति, कथं शिक्षते, निर्णयं करोति, कार्यं च करोति इति अध्ययनं करोति। कृत्रिम बुद्धिमत्ता शिक्षण क्षेत्रे क्रान्ति कर्तुं क्षमता वर्तते। शिक्षायाम् अनेकविध प्रयोजनेषु अस्य उपयोगः कर्तुं शक्यते। यथा यथा कृत्रिम बुद्धिमत्ता विकसिता भवति तथा तथा नूतना क्षमता निरन्तरा आविष्कृता भवन्ति। छात्राणां शिक्षकाणां च लाभाय तस्य उपयोगः कर्तुं शक्यते। भवन्तः सर्वे एव जानन्ति यत् अद्यतने युगे विज्ञानस्य वेगः असाधारणः अस्ति। कृत्रिम बुद्धिमत्ता एतस्य विकासः मानवजीवनस्य प्रत्येक क्षेत्रे समाविष्टि। शिक्षायामपि
तस्य तीव्रतरः अन्ततः प्रभावो दृश्यते। यदा छात्रः कृत्रिम बुद्धिमत्या सहायेन अध्ययनं करोति तदा सो केवलं पाठं न पठति अपितु नूतना दृष्टिकोणेन चिन्तनं करोति। एषा नूतना यन्त्रविद्या छात्रं तर्कशीलं, विश्लेषकं तथा सृजनशीलं करोमि। पूर्वकाले छात्रः केवलं शिक्षकस्य कृपायै अपेक्षते स्म। सः श्रद्धावानं भूय अध्ययनं करोति स्म। अद्य तु कृत्रिम बुद्धिमत्ता तस्मै व्यक्तिरूपेण शिक्षणमार्गं निर्दिशति। कश्चित् छात्रस्य गणितविषये दुर्बलता अस्ति। AI तस्मै सरलमार्गेण शिक्षयति। चेत् अन्यस्य भाषायां रुचिः अस्ति तर्हि AI तत् संवर्धयति। एवं प्रत्येकस्य छात्रस्य विशेषगुणानुसारं शिक्षणं सुलभं भवति। AI आधारितं छात्रस्य बौद्धिकशक्तेः परिमाणं नापि सीमितं करोति अपितु तस्य जिज्ञासां जागरयति। यदा छात्रः कृत्रिम सहायेन कठिन प्रश्नानां समाधानं करोति तदा तस्य आत्मविश्वासो वर्धते, भयो निवर्तते, साहस उत्पद्यते। अतो वयमस्य बुद्धिमतया युगं स्वीकृत्य तस्य योग्यप्रयोगेन नवशिक्षायुगस्य निर्माणं कुरु। धन्यवादः। परम श्रद्धेय निर्णायक महोदय, नमो नमः, नमस्कारः। मम नाम पूजा अस्ति। अहम् एकादश कक्षायां पठामि। मम विद्यालय नाम राजकीय वरिष्ठ माध्यमिक विद्यालय वसुकेदारः अस्ति। अस्मिन् वादे अहं विपक्षे भाषितुम् इच्छामि। यदा छात्रस्य बौद्धिक विकासाय कृत्रिम बुद्धिमत्ता AI आवश्यकता नास्ति। यन्त्रज्ञानं शीघ्रं परन्तु चित्तस्य विकासः न कुरुतः। पठन् पाठन् चिन्तनं संवाद च युवा प्रज्ञा उद्भावयते। मम भगिनी उक्तवती यत् कृत्रिम बुद्धिमत्ता अभावेन सम्पूर्ण सृष्टेः विकासः सम्भवः नास्ति। एतत् तु हास्यप्रदम् अस्ति। भवन्तः विचारयन्तु, यदा शून्यस्य आविष्कारः DNA इत्यस्य शोधः गुरुत्वाकर्षण बलस्य अन्वेषणम् अभवत् तदा AI प्रणाल्या स्वप्ने अपि न आसन्। अतः शिक्षणस्य मूल परम्परानुसारम् अपि वयं ज्ञानस्य प्राप्तिं कर्तुं शक्नुमः। नूनम् अस्य युगस्य महती उपलब्धिः अस्ति कृत्रिम बुद्धिमत्ता, किन्तु एतत् सर्वं यन्त्रेभ्यः आश्रिते मानवबुद्धेः क्षयः आरभ्यते। यदा छात्रः प्रश्नम् अपि AI प्रणाल्या पृच्छति, उत्तरं न स्वयं जानाति, तदा तस्य मौलिक चिन्तन शक्ति नष्टः भवति। बुद्धि विकासे न केवलः ज्ञान संग्रहः अस्ति, अपितु च अनुभवं, प्रयोगं, संश्लेषणं च अपेक्षते। यन्त्रः केवलं तत्क्षणम् उत्तरं दातुं समर्थः भवति, परन्तु विचारं, सृजनशीलतां, नैतिकदृष्टिं न शिक्षयते। महोदय, AI हृदयहीन विद्या अस्ति। सा केवलम् आकलनं कृत्वा गणना कर्तुं समर्थः भवति, किन्तु मानवीय भावनां तस्य अतीव दुर्लभं विद्यते। येषां न विद्या न तपो न दानं, ज्ञानं न शीलं न गुणो न धर्मः, ते मर्त्यलोके भुवि भारभूता मनुष्यरूपेण मृगाश्चरन्ति। पुस्तकं पठितुं, गुरुं पृच्छतुम्, आत्मप्रयत्नं कर्तुं न इच्छ्यते। कृत्रिम बुद्धिमत्ता अत्याधिक उपयोगेन छात्रः आलसी, अवधानहीन च भवति। स्मरण शक्ति, चिन्तन शक्ति च नैसर्गिक बुद्धिता एव साध्यते एकमेव शिक्षकस्य मार्गदर्शनम्, अनुभव च सर्वोत्तम साधनं, किन्तु AI केवलं साधनं न तु समाधानम्। अतः मम अभिप्रायः अस्ति यत् कृत्रिम बुद्धिमत्ता उपयुक्ता भवेत्, परन्तु आवश्यक इति न वदनीय। अस्माकं गुरुकुलानां
यथा नीतिशतके भर्तिहरणा अपि उक्तम् रथस्येकं चक्रं भुजगयमिता सप्तदुर्गा निरालम्बो मार्गश्चरणविकलः सारथिरपि प्रवीर्यात्येवान्तं प्रतिदिनं पारस्य नभसा कार्यस्य सिद्धिः कृत्रिम बुद्धिमता नास्ति। अन्ते छात्रस्य बौद्धिक विकासाय कृत्रिम बुद्धिमत्ता AI आवश्यकता नास्ति। नमो नमः। धन्यवाद। नैनीताल जनपद सज्जः भवतु। राष्ट्रीय पाण्डुलिपि मिशन। नमस्सभाय अधिमञ्चं विराजमानाः निरक्षीरविवेकिनाः निर्णायकाः समुपस्थिताः आचार्याः छात्र-छात्राश्च अहमस्मि श्रेष्ठः। अद्य अहम् उत्तराखण्ड संस्कृत अकादमी द्वारा आयोजितायां सप्तदश संस्कृत महोत्सवस्य राज्यस्तरीय संस्कृत छात्र प्रतियोगितायां वरिष्ठ वर्गस्य आशुभाषण प्रतियोगितायां राष्ट्रीय पाण्डुलिपि मिशन विषये किञ्चित् वक्तुं कामये। महोदय, राष्ट्रीय पाण्डुलिपि मिशन भारत सर्वकारस्य एकम् अभिनवम् अभियानं वर्तते। अनेन अभियान माध्यमेन पाण्डुलिपीनां संरक्षणं संवर्धनं च भविष्यति। अस्य राष्ट्रीय पाण्डुलिपि अभियानस्य प्रारम्भः 2023 तमे अब्दे भारत सर्वकारस्य संस्कृति मन्त्रालयेन कृतः। अस्य राष्ट्रीय पाण्डुलिपि अभियानस्य प्रमुखोद्देश्यमस्ति पाण्डुलिपीनां संरक्षणं संवर्धनं च अस्ति। ये पाण्डुलिपयः दूषिताः सन्ति अथवा दूषणतां यान्ति तेषां पाण्डुलिपीनां दीर्घकालिक संरक्षणम् अस्य अभियानस्य प्रमुखोद्देश्यमस्ति। धन्यवाद। आचार्यः चाणक्यः। मम विषयः अस्ति आचार्यः चाणक्यः। उत्साहवर्धयन्तु एतस्य छात्राः। आचार्य चाणक्य। गत
कथं बुद्धिसारांच चित्तेस्ते भावान् उपस्थापयाम्यत्र सदा किञ्चनोऽहं तथापि प्रयत्नं समक्षे गुरूणां सुदीपं हि नीत्वावलोके च सूर्यम् अधिमञ्चं विराजमानाः नीरक्षीर विवेकिनो निर्णायक महोदयाः आदरणीयाः गुरुवृन्दाः उपस्थिताः श्रोतारश्च तत्र सर्वान् सादरं नमस्कृत्य साक्षात् कृशं प्रति वन्दनामि। मम विषयो वर्तते आचार्य चाणक्यः इति विषयम् अधिकृत्य किञ्चित् वक्तुकामोऽस्मि। आशासे अत्र उपस्थिताः सर्वेपि ध्यानेन श्रोष्यन्ति मम उत्साहवर्धनं च करिष्यामि। मान्याः अद्य अहं भवन्तः समक्षं भारतभूमेः तस्मिन् महामनीषिणि विषये मम मन्तव्यानि निवेदयितुम् उपस्थितः अस्मि, यस्य बुद्धिप्रतिभा नीतिज्ञानं च अद्यापि अस्माकं हृदयेषु दीप्यमानमस्ति। स एव महामहिम आचार्य चाणक्यः। आचार्य चाणक्यः विष्णुगुप्तः कौटिल्यः इत्यपि प्रसिद्धः। आचार्य चाणक्यः केवलम् एकः पुरुषः नासीत्, अपि तु एकः युगद्रष्टा आसीत्। तेन स्वबुद्धिशौर्येण देशभक्त्या च सम्पूर्ण भारते नूतनं राजनैतिकं स्वरूपं प्रदत्तं। यदा नन्दवंशीयाः अन्यायेन जनमानसं पीडयन्ति स्म तदा आचार्य चाणक्यः स्वधैर्येण अन्यायस्य विनाशं कृत्वा धर्माधिष्ठितं शासनं प्रतिष्ठापितवान्। सः गुरुत्वेन चन्द्रं गुप्तं नाम निर्धन बालकं शिक्षया संस्कारेण राष्ट्रनिष्ठयाश्च संवर्ध्य महान् सम्राटं कृतम्। एषा कथा अस्मान् एतत् बोधयति यत् सच्चरित्रः गुरोः कृपया साधारणः शिष्यः अपि असाधारणः भवितुमर्हति। तेन रचितम् अर्थशास्त्रं चाणक्यनीतिश्च अद्यापि शासनशास्त्रस्य अर्थनीतेः च जीवन व्यवस्थापनस्य मूलाधारत्वेन स्वीक्रियते। तस्य प्रत्येकं वचनम् अनुभवामृतसिक्तं यथा रसपूर्णं च अस्ति। यथा स एव उक्तवान् सुखार्थिनः कुतो विद्या नास्ति विद्यार्थिनः सुखम्। अस्य अर्थः यः केवलं सुखमिच्छति सः विद्यां न लभते, यः च विद्यामिच्छति सः सुखं न लभते। एषः सुभाषितः अस्मान् सत्यस्य त्यागस्य लक्ष्यनिष्ठायाश्च महत्त्वं बोधयति। आचार्य चाणक्यः अस्मान् उपदिशत् यत् राष्ट्रस्य बलं शस्त्रेषु न अपि तु चिन्तनशक्तौ निहिता अस्ति। अतः अस्माभिः चाणक्यनीतिम् आदर्शरूपेण स्वीकरोतु। विवेकं संयमं दृढनिश्चयं च जीवनमार्गे प्रतिष्ठापयामः। एवं कृत्वा वयं सर्वे पुनः भारतं विश्वगुरुं कर्तुं समर्थाः भविष्यामः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। उत्साहवर्धयन्तु एतस्य छात्रस्य